अथाष्टाचत्वारिंशः सर्गः। पृष्ट्वा तु कुशलम् तत्र परस्परसमागमे कथान्ते सुमतिर्वाक्यम् व्याजहार महामुनिम्। इमौ कुमारौ भद्रम् ते देवतुल्यपराक्रमौ गजसिंहगतिवीरौ शार्दूलवृषभोपमौ पद्मपत्रविशालाक्षौ खड्गतूणीधनुर्धरौ अश्विनाविव रूपेण समुपस्थितयौवनौ यदृच्छयैव गाम् प्राप्तौ देवलोकादिवामरौ कथम् बध्यामिह प्राप्तौ किमर्थम् कस्य वा मुने भूषयन्ताविमम् देशम् चन्द्रसूर्याविवाम्बरम् परस्परेण सदृशौ प्रमाणेऽङ्गितचेष्टितैः किमर्थम् च नरश्रेष्ठौ सम्प्राप्तौ दुर्गमे पथि परायुधधरौ वीरौ श्रोतुमिच्छामि तत्त्वतः तस्य तद्वचनम् श्रुत्वा यथा वृत्तम् न्यवेदयत् सिद्धाश्रमनिवासम् च राक्षसानाम् वधम् यथा विश्वामित्रवचः श्रुत्वा राजा परमविस्मितः अतिथि परमम् प्राप्तौ पुत्रौ दशरथस्य तौ पूजयामास विधिवत् सत्कारार्हौ महाबलौ ततः परमसत्कारम् सुमतेः प्राप्य राघवौ उष्य तत्र निशामेकाम् जग्मतुर्मिथिलाम् ततः ताम् दृष्ट्वा मुनयः सर्वे जनकस्य पुरीम् शुभाम् साधु साध्विदिशम् सन्तो मिथिलाम् समपूजयन् मिथिलोपवने तत्र आश्रमम् दृश्य राघवः पुराणम् निर्जनम् रम्यम् पप्रच्छ मुनिपुङ्गवम् इदमाश्रमसङ्काशम् किन्विदम् मुनिवर्जितम् श्रोतुमिच्छामि भगवन् कस्यायम् पूर्व आश्रमः तच्छ्रुत्वा राघवेणोक्तम् वाक्यम् वाक्यविशारदः प्रत्युवाच महातेजा विश्वामित्रो महामुनिः हन्त ते कथयिष्यामि शृणु तत्त्वेन राघव यस्यैतदाश्रमपदम् शब्दम् कोपान्महात्मनः गौतमस्य नरश्रेष्ठ पूर्वमासीन्महात्मनः आश्रमो दिव्यसङ्काशः सुरैरपि सुपूजितः स चात्र तप आतिष्ठदहल्या सहितः पुरा वर्षपूगान्यनेकानि राजपुत्रमहायशः तस्यान्तरम् विदित्वा च सहस्राक्षः शचीपतिः मुनिवेशधरो भूत्वा अहल्यामिदमब्रवीत् ऋतुकालम् प्रतीक्षन्ते नार्थिनः सुसमाहिते सङ्गमम् त्वहमिच्छामि त्वया सह सुमध्यमे मुनिवेशम् सहस्राक्षम् विज्ञाय रघुनन्दन मतिम् चकार दुर्मेधा देवराजकुतूहलात् अथाब्रवीत् सुरश्रेष्ठम् कृतार्थेनान्तरात्मना कृतार्थास्मि सुरश्रेष्ठ गच्छ शीघ्रमितः प्रभो आत्मानम् माम् च देवेश सर्वथा रक्ष गौतमात् इन्द्रस्त्वप्रहसन् वाक्यमहल्यामिदमब्रवीत् शुश्रोणि परितुष्टोऽस्मि गमिष्यामि यथा गतम् एवम् सङ्गम्यतु तदा निश्चक्रामोटजात्ततः ससम्भ्रमात्वरन् राम शङ्कितो गौतमम् प्रति गौतमम् सददर्शाथ प्रविशन्तम् महामुनिम् देवदानवदुर्धर्षम् तपोबलसमन्वितम् तीर्थोदकपरिक्लिन्नम् दीप्यमानमिवानलम् गृहीतसमिधम् तत्र सकुशम् मुनिपुङ्गवम् दृष्ट्वा सुरपतिस्त्रस्तो विषण्णवदनोऽभवत् अथ दृष्ट्वा सहस्राक्षम् मुनिवेशधरम् मुनिः दुर्वृत्तम् वृत्तसम्पन्नो रोषाद्वचनमब्रवीत् मम रूपम् समास्थाय कृतवानसि दुर्मते अकर्तव्यमिदम् यस्माद्विफलस्त्वम् भविष्यसि गौतमेनैव मुक्तस्य सुरोषेण महात्मना पेततुर्वृषणौ भूमौ सहस्राक्षस्य तत्क्षणात् तथा शप्त्वा च वैशक्रम् भार्यामपि च शप्तवान् इह वर्षसहस्राणि बहूनि निवसिष्यसि वातभक्षानि राहारा तप्यन्ति भस्मशायिनी अदृश्या सर्वभूतानामाश्रमेऽस्मिन् वसिष्यसि यदा त्वेतद्वनम् घोरम् रामो दशरथात्मजः आगमिष्यति दुर्धर्षस्तदा पूता भविष्यसि तस्यातिथ्येन दुर्वृत्ते लोभमोहविवर्जिता मत्सकाशम् मुदा युक्ता स्वम् वपुर्धारयिष्यसि एवमुक्त्वा महातेजा गौतमो दुष्टचारिणी
इममाश्रममुत्सृज्य सिद्धचारणसेविते हिमवच्छिखरे रम्ये तपस्तेपे महातपाः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 48 सर्गः।